अब प्यारी माता जी हस्त प्रक्षालन केशाय नमः, हस्त प्रक्षालन केशाय गोविंदाय नमो नमः। भैया इधर आ जाइए। हस्त प्रक्षालन केशाय गोविंदाय नमो नमः। लीजिए थोड़ा जल पिएंगे। ओम केशवाय नमः, नारायणाय नमः, ओम माधवाय नमः, पी लीजिए। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय, पी लीजिए। ओम हस्त प्रक्षालन केशाय नमः। थोड़ा थोड़ा जल पी लेंगे। आज में सीधा हाथ भैया, सीधा हाथ को आगे उपयोग करेंगे। ओम हाथ धुल लेंगे अपना। हस्त प्रक्षालन केशाय नमः, हस्त प्रक्षालन केशाय नमः, हस्त प्रक्षालन केशाय नमः, हस्त प्रक्षालन केशाय नमः। ओम अवित्रा पवित्रो वा सर्वावस्थांगतो वा यः स्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तर पुण्डरीकाक्ष पुनातु, पुण्डरीकाक्ष पुनातु, पुण्डरीकाक्ष पुनातु। ओम महामाई का ध्यान करेंगे बड़े ध्यान से। देखिए यही कार्य शुरू में जो स्टार्ट होने जा रहा है, वही महामाई आपकी सबकी प्रार्थना स्वीकार करेंगी। आप सभी लोग हाथ जोड़ के प्रार्थना करेंगे। ओम स्वस्ति न इंद्र वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। त्रेकादश मारुतः पृश्निमातरः शुभं यावानो विदथे खुजग्मयः, अग्निजिह्वा मनवः सूरचक्षसो विश्वे नो देवा अवसा गमन्निह। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं यदायुः। शतमिन्नु शरदो अन्ति देवा चित्रा शक्रा जरसन्तनूनां, पुत्रासो यत्र पितरो भवन्ति। मा नो मदियारि रिखतायुर्गन्तोः। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः, विश्वे देवा अदितिः पञ्चजना, अदितिर्तमदितिर्ब्रह्मा, शान्तिरन्तरिक्षं, शान्तिः पृथिवी, शान्तिरापः, शान्तिरोषधयः, शान्तिः वनस्पतयः, शान्तिर्विश्वे देवाः, शान्तिर्ब्रह्म, शान्तिः सर्वं, शान्तिः सामा शान्ति।